ஸ்ரீமாத்ரே நமக ஸ்ரீ குரு பியோ நமக நமஸ்காரம் புஷ்பாஞ்சலி ஸ்தோத்ரம் மற்றும் ஸ்ரீ லலிதாம்பா நீராஞ்சனம் சொல்லலாம் இந்த ஸ்ரீ லலிதாம்பிகையின் நூத்தி எட்டு திவ்ய நாமங்களை கொண்ட இந்த ஸ்தோத்திரத்தை சொல்வதால் கேட்பதால் ஒருவர் சகல ஐஸ்வர்யங்களையும் பெற்று நோய் நொடியில்லாத ஆரோக்கியமான வாழ்வை பெறுகிறார்கள் இந்த மந்திரத்தை தினமும் சொல்லும் மனிதன் தனது நியாயமான ஆசைகள் கோரிக்கைகள் அனைத்தையும் அடைகிறான் அவன் பல பிறவைகளில் செய்த பாபங்கள் அழிகிறது அத்துடன் சொல்பவர்களுக்கு இன்பத்தையும் முடிவில் அப்படின்னு இந்த ஸ்தோத்திரத்தோட பல சொல்றது லலிதையின் இந்த மூன்று ஸ்தோத்திரங்களுமே மிக மிக சக்தி வாய்ந்தவை சுபிக்ஷத்தை தரவல்லது எப்பேற்பட்ட துன்பங்களையும் நீக்கும் சக்தி படைத்தது இந்த நன்னாளில் உங்களது வேண்டுதல்களை வைத்து இதை அனைவரும் ஒரு சொல்லி பலன் பெற தவறாதீர்கள் நம்ம ஸ்தோத்திரத்தை பார்க்கலாம் ஸ்ரீ லலிதா அஷ்டோத்திர சத்தநாம திவ்ய ஸ்தோத்திரம் ஸ்ரீ கணேசாய நம ஸ்ரீ லலிதா தேவியை நம சிவப்பிரியா சிவாராத்யா சிவேஷ்டா சிவகோமலா शिवोत्सवा शिवरसा शिव दिव्य शिखामणिः शिवपूर्णा शिव गणा शिवस्ता शिववल्लभा शिवाभिन्ना शिवार्दांगी शिवा दीना शिवङ्करि शिवनाम जपासक्ता शिवसान्निध्यकारिणी शिवशक्ति शिवाध्यक्षा शिवकामेश्वरि शिवा शिवयोगीश्वरि देवी शिवाज्ञा वशवर्तिनी शिवविद्यार्थिनिपुणा शिव पञ्चाक्षरप्रिया शिवसौभाग्यसम्पन्ना शिवकैङ्कर्यकारिणी शिवाङ्कस्ता शिवासक्ता शिव कैवल्यदायिनी शिवक्रीडा शिवनिधि शिवाश्रय समन्विता शिवलीला शिवकला शिवकान्ता शिवप्रदा शिवश्री ललिता देवी शिवस्य नयनामृता शिवचिन्ता मणिपदा शिवस्य हृदयोज्ज्वला शिवोत्तमा शिवाकारा शिवकामप्रपूरिणी शिवलिङ्गार्चनपरा शिवालिङ्गनकौतुकी शिवालिङ्गन कौतुकी शिवलोकनिवासिनी शिवकैलासनगरस्वामिनी शिवरञ्जिनी शिवस्याहोपुरुषिका शिवसङ्कल्पपूरका शिवसौन्दर्य सर्वाङ्गी शिवसौभाग्यदायिनी शिवशब्दैकनिरता शिवध्यानपरायणा शिव

शिवज्ञानप्रदा शिवविलासिनि शिवसम्मोहनकरि शिवसाम्राज्यशालिनि शिव साक्षात् ब्रह्म विद्या शिव शिवात्मिका शिवकार्यैक चतुरा शिवशास्त्र शिवस्य हितकारिणि शिवोज्ज्वला शिव शिवभोग सुकङ्करी शिवस्य नित्यतरुणी शिवकल्पकवल्लरी शिवबिल्वार्चनकरी शिव भक्तार्तिभञ्जनी शिवाक्षिकुमुदज्योत्स्ना शिव श्रीकरुणाकरा शिवानन्द सुधापूर्णा शिवभाग्याब्धिचन्द्रिका शिवशक्त्यैक ललिता शिवक्रीडारसोज्वला शिवप्रेम महारत्नकाठिन्यकलशस्तनी शिवलालितलाक्षार्द्रचरणाम्बुज कोमला शिवचित्तैकहरणव्यालोलगणवेणिका शिवाभीष्टप्रधान शिवेतर महातापनिर्मूलामृतवर्षिणि शिवयोगीन्द्र दुर्वासमहिं न स्तुतितोषिता शिवभक्ताग्रगण्येश विष्णुब्रह्मेन्द्र वन्दिता शिव मायासमाक्रान्तमहिषासुरमर्दिनि शिवद्विजार्भकस्तन्यज्ञानक्षीरप्रदायिनी शिवातिप्रियभक्तादिनन्दिभृङ्गिरिटिस्तुता शिवानलसमुद्भूत भस्मोद्दूलितविग्रहा इत्ये इत्येतल्लितानाम्नामष्टोत्तरशतं मुने अनेकजन्म ललिताप्रीतिदायकं ललिताप्रीतिदायकम् सर्वैश्वर्यप्रदम् नृणामादिव्याधिनिवारणं यो मर्त्यः पठते नित्यं सर्वान् कामानवाप्नुयात् इति श्रीलितोपाख्यानि स्तोत्रखण्डी श्रीलिताष्टोत्रशतनामस्तोत्रम् सम्पूर्णं श्रीगुरुभ्यो नमः श्रीललितापुष्पाञ्जलिस्तोत्रम् श्रीगणेशाय नमः श्रीललितात्रिपुरसुन्दर्यै नमः ॐ समस्तमुनियक्ष किं पुरुष सिद्धविद्यादर ग्रहासुरसुराप् सरोगणमुखैर्गणैः सेविते निवृत्तिलकाम्बरा प्रकृतिशान्तिविद्या कला कलापमधुराकृते कलित एष पुष्पाञ्जलिः त्रिवेद कृतविग्रहे त्रिविद कृत्यसन्दायिनि त्रिरूप त्रिपुरमार्गसञ्चारिणि त्रिलोचनकुटुम्बिनि त्रिगुणसंविदुद्युत्पदे त्रयी त्रिपुरसुन्दरि त्रिजगदीशि पुष्पाञ्जलिः पुरन्दर जलादिपान्तकुबेरक्षोहर प्रभृतिवन्दनानन्दिते प्रवालपदपीटिकानिकटनित्यवर्ति स्वभो विरिञ्चि विहितस्तु ते विहित एष पुष्पाञ्जलिः गदा नतिबलादहङ्कृतिरुदेति विद्या भयस्तपो सौरभकवित्वसंविन्मये जरामरण जन्म जम्बयमुपैति तस्यै समा किल समीहितप्रसव भूमि तुभ्यं नमः निरावरण संविदुद्भ्रम परात्परचिदेकतावरशरीरिणि स्वैरिणि रसायनतरङ्गिनी रुचितरङ्गसञ्चारिणि प्रकाम परिपूरिणि प्रकृत पुष्पाञ्जलिः तरङ्गयति सम्पदं संहरत्यापदं सुखं वितरति श्रियं परिचिनोति हन्ति द्विषः क्षिनोति दुरितानि यत्प्रणतिरम्ब तस्यै सदा शिवङ्करी शिवे पदे शिवपुरन्द्रितुभ्यं नमः शिवे शिव सुशीतलामृततरङ्गगन्धोल्लसन् नवावरणदेवते नवनवामृतस्पन्दिनी गुरुक्रमपुरस्कृते गुणशरीरनित्योज्ज्वले षडङ्गपरिवारिते कलित एष पुष्पाञ्जलिः त्वमेव जननी पिता त्वमत त्वमतबन्धस्त्वं सखा त्वमायुरपरा त्वमाभरणमात्मनस्त्वं कलाः त्वमेव वपुषस्थितिस्त्वमखिला यतिस्त्वं गुरुः प्रसीद परमेश्वरी प्रणतपात्रितुव्यं नमः कञ्जासनादिसुरवृन्दलसत्किरीटकोटी प्रदर्शनसमुज्ज्वलदङ्ग्रिपीठे त्वामेवयामि शरणं विगतान्यभावं दीनं विलोकय दीनं विलोकय यदार्द्रविलोकनेन दीनं विलोकय यदार्द्रविलोकनेन श्री ललिताम्बा नीराञ्जनं श्रीगणेशाय नमः श्रीललितात्रिपुरसुन्दर्यै नमः जय देवि जय देवि जय सुन्दरि तनये जय सुन्दरि ललिते शश्वद्वसतिं कुरु भोरीश्वरि मम हृदये जय देवि जगदम्बा जय देवि जय देवि, जय सुन्दरि तनये जय सुन्दरि ललिते शश्वद्वसतिं कुरु भोरीश्वरि मम हृदये जय देवि जगदम्बा बिन्दुत्रिकोणसखितं षट्कोणं वृत्तं तदुपरि वसुदलपत्रं वर्तुलमपि दत्तं द्विगुणीकृतवसुपत्रं मोहितहरचित्तं द्वारचतुष्टयनिर्मितयन्त्रोपरितन्त्रं निर्मितयन्त्रोपरितन्त्रं जय देवि जय देवि विजय सुन्दरि तणये जय सुन्दरि ललिते शश्वद्वसतिं कुरु मम हृदये जय देवि जगदम्बा लशे पूजितपूरितमादारम् तस्मिन्नर्पितपूजितपूरितमादारम् एवं पञ्चावर्णितकर्णितगुणसारं देहि दुर्घटसंसारं जय देवि जय देवि जय सुन्दरितनये जय सुन्दरि ललिते शश्वद्वसतिं कुरु भोरीश्वरि मम हृदये जयदेवि जगदम्बा कलशामृतजलपूजितनवपात्रसमेतम् नवपात्रसमेतं गणपतियोगिनी बटुकक्षेत्राधिपयुक्तम् अर्चनविधिना सहितं श्रीगुरुविधियुक्तं तारकपण्डितविद्याभक्त्या किल दत्तं जय देवि जय देवि जय सुन्दरि तनये जय सुन्दरि ललिते शश्वद्वसतिं कुरभोरीश्वरि मम हृदये जय देवि जगदम्बा जय देवि जय देवि जय सुन्दरि तनये जय सुन्दरि ललिते शश्वद्वसतिं कुरभोरीश्वरि मम हृदये जय देवि जगदम्बा जय देवि जगदम्बा श्रीलिताम्बाणीराञ्जनं सम्पूर्णं श्रीगुरुभ्यो नमः